श्री गणेशाय नमः। अथ श्री लक्ष्मी नारायण कवच। श्री भैरव उवाच। अधुना देवी वक्ष्यामि लक्ष्मीनारायणस्य ते कवचं मन्त्रगर्भं च वज्रपञ्जरकाख्यया। श्रीवज्रपञ्जरं नाम कवचं परमाद्भुतं रहस्यं सर्वदेवानां साधकानां विशेषतः यं धृत्वा भगवान् देवः प्रसीदति परः पुमान्। यस्य धारणमात्रेण ब्रह्मा लोकपितामहः ईश्वरोऽहं शिवो भीमो वासवोऽपि दिवस्पतिः। सूर्यस्तेजो निधिर्देवी चन्द्रमास्तारकेश्वरः वायुश्च बलवान् लोके वरुणो यादसाम्पतिः। कुबेरोऽपि धनाध्यक्षो धर्मराजो यमः स्मृतः यं धृत्वा सहसा विष्णुः संहरिष्यति दानवान्। जघान रावणादिश्च किं वक्ष्येऽहमतः परम्। कवचस्यास्य सुभगे कथितोऽयं मुनिः शिवः त्रिष्टुप्छन्दो देवता च लक्ष्मीनारायणो मतः। रमाबीजं पराशक्तिस्तारं कीलकमीश्वरी भोगापवर्गसिद्ध्यर्थं विनियोग इति स्मृतः। ॐ अस्य श्री लक्ष्मीनारायणकवचस्य शिवः ऋषिः त्रिष्टुप्छन्दः श्रीलक्ष्मीनारायणदेवता। श्रीं बीजां ह्रीं शक्तिः ॐ कीलकं भोगापवर्गसिद्ध्यर्थे पाठे विनियोगः। अथ ध्यानम्। पूर्णेन्दुवदनं पीतवसनं कमलासनं लक्ष्म्याश्रितं चतुर्बाहुं लक्ष्मीनारायणं भजे। अथ कवचम्। ॐ वासुदेवो वतु मे मस्तकं सशिरोरुहं ह्रीं ललाटं सदा पातु लक्ष्मी विष्णुः समन्ततः। ह्यसौ नेत्रेवताल्लक्ष्मी गोविन्दो जगतां पतिः। ह्रीं नासां सर्वदा पातु लक्ष्मी दामोदरः प्रभुः। श्रीं मुखं सततं पातु देवो लक्ष्मी त्रिविक्रमः। लक्ष्मीकण्ठं सदा पातु देवो लक्ष्मी जनार्दनः। नारायणाय बाहू मे पातु लक्ष्मी गदाग्रजः। नमः पार्श्वौ सदा पातु लक्ष्मी नन्दैकनन्दनः। अं आं ईं ईं पातु वक्षो ॐ लक्ष्मी त्रिपुरेश्वरः। ॐ ॐ ह्रीं ह्रीं पातु कुक्षिं ह्रीं लक्ष्मी गरुडध्वजः। ह्रीं ह्रीं ऐं ऐं पातु पृष्ठं ह्सौः लक्ष्मी नृसिंहकः। ॐ ॐ अं अः पातु नाभिं ह्रीं लक्ष्मी विष्टरस्रवः। खं खं गं घं गुदं पातु श्रीं लक्ष्मी कैटभान्तकः। चं छं जं झं पातु शिश्नं लक्ष्मी लक्ष्मीश्वरः प्रभुः। ठं ठं डं ढं कटिं पातु नारायणाय नायकः। तं थं दं धं पातु चोरु नमो लक्ष्मी जगत्पतिः। पं फं बं भं पातु जानु ॐ ह्रीं लक्ष्मी चतुर्भुजः। यं रं लं वं पातु जङ्घे ह्सौः लक्ष्मी गदाधरः। शं शं सं हं पातु गुल्फौ ह्रीं श्रीं लक्ष्मी रथाङ्गभृत्। लं क्षः पादौ सदा पातु मूलं लक्ष्मी सहस्रपात्। अङं यं अणं नं मं मे पातु लक्ष्मी सह सकलं वपुः। इन्द्रो मां पूर्वतः पातु वह निर्वहनौ सदावतु। यमो मां दक्षिणे पातु नैररित्यां निररितिश्च मां। वरुणः पश्चिमे व्यान्मां वायव्येवतु मां मरुत्। उत्तरे धनदः पायात् ऐशान्यामीश्वरो वतु। वज्रशक्तिदण्डखड्ग पाशयष्टिध्वजाङ्किताः सशूलाः सर्वदा पान्तु दिगीषाः परमार्थदाः। अनन्तः पात्वधो नित्यम् ऊर्ध्वे ब्रह्मावताच्च मां। दशदिक्षु सदा पातु लक्ष्मीनारायणः प्रभुः। प्रभाते पातु मां विष्णुर्मध्याह्ने वासुदेवकः। दामोदरोऽवतात्सायं निषादौ नरसिंहकः। शङ्कर्षणोर्ध्वरात्रे व्यात् प्रभाते व्यात् त्रिविक्रमः। अनिरुद्धः सर्वकालं विश्वक्सेनश्च सर्वतः। रणे राजकुले द्यूते
विवादे शत्रुसङ्कटे ॐ ह्रीं ह्सौः ह्रीं श्रीं मूलं लक्ष्मीनारायणोऽवतु ॐ ॐ ॐ रणराजचौररिपुतः पायाच्च मां केशवः ह्रीं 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 ह्यः हाय ह्सौः ह्यसे ह्सौः वह्निर्वतान् माधवः ह्रीं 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 जलपर्वताग्निभयतः पायादनन्तो विभुः श्रीं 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 शशशाललं प्रतिदिनं लक्ष्मीधवः पातु माम् इतीदं कवचं दिव्यं वज्रपञ्जरकाभिधं लक्ष्मीनारायणस्येष्टं चतुर्वर्गफलप्रदं सर्वसौभाग्यनिलयं सर्वसारस्वतप्रदं लक्ष्मीसंवननं तत्त्वं परमार्थरसायनं मन्त्रगर्भं जगत्सारं रहस्यं त्रिदिवौकसां दशवारं पठेद् रात्रौ रतान्ते वैष्णवोत्तमः स्वप्ने वरप्रदं पश्येत् लक्ष्मीनारायणं सुधिः त्रिसन्ध्यं यः पठेन्नित्यं कवचं मन्मुखोदितं स याति परमं धाम वैष्णवं वैष्णवेश्वरः महाचीनपदस्थोऽपि यः पठेदात्मचिन्तकः आनन्दपूरितस्तूर्णं लभेत् मोक्षं स साधकः गन्धाष्टकेन विलिखित रवौ भूर्जे जपन्मनुं पीतसूत्रेण संवेष्ट्य सौवर्णेनाथ वेष्टयेत् धारयेत् कुटिकां मूर्ध्नि लक्ष्मीनारायणं स्मरन् रणे रिपुन् विजित्याशु कल्याणी गृहमाविशेत् वन्ध्या वा काकवन्ध्या वा मृतवत्सा च याङ्गना सा बध्नीयान् कण्ठदेशे लभेत् पुत्रांश्चिरायुषः गुरुपदे सतो धृत्वा गुरुं ध्यात्वा मनुं जपन् वर्णलक्षपुरश्चर्या फलमाप्नोति साधकः बहुनोक्तेन किं देवि कवचस्यास्य पार्वती विनानेन न सिद्धिः स्यान् मन्त्रस्यास्य महेश्वरी सर्वागमरहस्याढ्यं तत्त्वात् तत्त्वं परात् परम् अभक्ताय न दातव्यं कुचैलाय दुरात्मने दीक्षिताय कुलीनाय स्वशिष्याय महात्मने महाचीनपदस्थाय दातव्यं कवचोत्तमं गुह्यं गोप्यं महादेवी लक्ष्मीनारायणप्रियं वज्रपञ्जरकं वर्म गोपनीयं स्वयोनिवत् अथ श्री सत्यनारायण मंगल स्तोत्र सत्यावताररूपाय मंगलाभरणाङ्घ्रये पम्पातीरनिवासाय सत्यदेवाय मङ्गलं स्थितमन्नवरग्रामे प्रियसत्यव्रतं प्रभुं स्मरामि वरदातारं सत्यदेवाय मङ्गलं द्वारे कनकदुर्गाते वनदुर्गगिरिस्थिता रामस्तु व्रतशालायां सत्यदेवाय मङ्गलं सत्यनारायणायास्तु सेव्यमानाय निर्जरैः कलिकल्मषनाशाय सत्यदेवाय मङ्गलं सत्याय सत्यरूपाय सत्यानन्दस्वरूपिणे हरिहरस्वरूपाय सत्यदेवाय मङ्गलं अनन्तपद्मनाभाय माङ्गल्यगुणशालिने सेव्यायानन्तलक्ष्म्या च सत्यरूपाय मङ्गलं पद्मनाभस्वरूपाय पर्वतोपरिवासिने सत्यवत्या समेताय सत्यरूपाय मङ्गलं सत्यव्रतस्वरूपाय व्रताचरणमोदिने नित्यव्रतस्वरूपाय सत्यरूपाय मङ्गलं अभीष्टसिद्धिदात्रे च सर्वसद्गुणरूपिणे आश्रितावनदक्षाय सत्यरूपाय मङ्गलं श्रीकृष्णशास्त्रिणा बद्ध यन्त्रमध्यस्थिताय च श्रीकृष्णवंशपालाय सत्यरूपाय मङ्गलम् अथ श्री पुरुषोत्तम स्तोत्र धर्मराज उवाच नमस्ते भगवन् देव लोकनाथ जगत्पते क्षीरोदवासिनं देवं शेषभोगानुशायिनं वरं वरेण्यं वरदं कर्तारम् अकृतं प्रभुं विश्वेश्वरमजं विष्णुं सर्वज्ञं पराजितं नीलोत्पलदलश्यामं पुण्डरीकनिभीक्षणं सर्वज्ञं निर्गुणं शान्तं जगद्धातारमव्ययं सर्वलोकविधातारं
सर्वलोकसुखावहं पुराणं पुरुषं वेद्यं व्यक्ताव्यक्तं सनातनं परावराणां स्रष्टारं लोकनाथं जगद्गुरुं श्रीवत्सोरस्कसंयुक्तं वनमालाविभूषितं पीतवस्त्रं चतुर्बाहुं शङ्खचक्रगदाधरं हारकेयूरसंयुक्तं मुकुटाङ्गदधारिणं सर्वलक्षणसम्पूर्णं सर्वेन्द्रियविवर्जितं कूटस्थमचलं सूक्ष्मं ज्योतिरूपं सनातनं भावाभावविनिर्मुक्तं व्यापिनं प्रकृतेः परं नमस्यामि जगन्नाथ मीश्वरं सुखदं प्रभुं अनन्तं पुण्डरीकाक्षं भक्तानुग्रहकारकं भवबन्धविनाशाय नमामि पुरुषोत्तमं भक्ताभीष्टप्रदातारं दयानिधिमनुत्तमं संसारार्णवतारं तं वन्दे विष्णुं सनातनं यस्य स्मरणमात्रेण पापसङ्घः प्रणश्यति शान्तिर्भवति लोकेषु तं वन्दे गरुडध्वजं लक्ष्मीकान्तं जगन्नाथं राधिकारमणं हरिम् आनन्दरूपिणं देवं नमामि मधुसूदनं पुरुषोत्तममासेतु स्तोत्रमेतत् पठेन्नरः धर्मार्थकाममोक्षांश्च लभते नात्र संशयः इदं पुण्यतमं स्तोत्रं धर्मराजेन भाषितं यः शृणोति सदा भक्त्या विष्णुलोकं स गच्छति। अथ श्रीमद्भगवद्गीता पञ्चदशोऽध्यायः। श्रीभगवानुवाच ऊर्ध्वमूलमधः शाखम् अश्वत्थं प्राहुरव्ययं छन्दांसि यस्य पर्णानि यस्तं वेद स वेदवित् अधश्चोर्ध्वं प्रसृतास्तस्य शाखा गुणप्रवृद्धा विषयप्रवालाः अधश्च मूलान्यनुसन्ततानि कर्मानुबन्धीनि मनुष्यलोके न रूपमस्येह तथोपलभ्यते नान्तो न चादिर्न च सम्प्रतिष्ठा अश्वत्थमेनं सुविरूढमूलम् असङ्गशस्त्रेण दृढेन छित्त्वा ततः पदं तत्परिमार्गितव्यं यस्मिन् गता न निवर्तन्ति भूयः तमेव चाद्यं पुरुषं प्रपद्ये यतः प्रवृत्तिः प्रसृता पुराणी निर्मानमोहाजितसङ्गदोषा अध्यात्मनित्या विनिवृत्तकामाः द्वन्द्वैर्विमुक्ताः सुखदुःखसंज्ञैर्गच्छन्त्यमूढाः पदमव्ययं तत् न तद्भाषयते सूर्यो न शशाङ्को न पावकः यद्गत्वा न निवर्तन्ते तद्धाम परमं मम ममैवांशो जीवलोके जीवभूतः सनातनः मनः षष्ठानीन्द्रियाणि प्रकृतिस्थानि कर्षति शरीरं यद्वाप्नोति यच्चाप्युत्क्रामतीश्वरः गृहीत्वैतानि संयाति वायुर्गन्धानि वाशयात् श्रोत्रं चक्षुः स्पर्शनं च रसनं घ्राणमेव च अधिष्ठाय मनश्चायं विषयानुपसेवते उत्क्रामन्तं स्थितं वापि भुञ्जानं वा गुणान्वितं विमूढानानुपश्यन्ति पश्यन्ति ज्ञानचक्षुषः यतन्तो योगिनश्चैनं पश्यन्त्यात्मन्यवस्थितं यतन्तोऽप्यकृतात्मानो नैनं पश्यन्त्यचेतसः यदादित्यगतं तेजो जगदभासयतेऽखिलं यच्चन्द्रमसि यच्चाग्नौ तत्तेजो विद्धि मामकं गामाविश्य च भूतानि धारयाम्यहमोजसा पुष्णामि चौषधिः सर्वाः सोमो भूत्वा रसात्मकः अहं वैश्वानरो भूत्वा प्राणिनां देहमाश्रितः प्राणापानसमायुक्तः पचाम्यन्नं चतुर्विधं सर्वस्य चाहं हृदि सन्निविष्टो मत्तः स्मृतिर्ज्ञानमपोहनै च वेदैश्च सर्वैरहमेव वेद्यो वेदान्तकृतवेदविदेव चाहं द्वाविमौ पुरुषौ लोके क्षरश्चाक्षर एव च क्षरः सर्वाणि भूतानि कूटस्थोऽक्षर उच्यते उत्तमः पुरुषस्त्वन्यः परमात्मेत्युदाहृतः यो लोकत्रयमाविश्य बिभर्त्यव्यय ईश्वरः यस्मात्क्षरमतीतोऽहम् अक्षरादपि चोत्तमः
अतोऽस्मि लोके वेदे च प्रथितः पुरुषोत्तमः यो मामेवं सम्मूढो जानाति पुरुषोत्तमं स सर्वविद् भजति मां सर्वभावेन भारत इति गुह्यतमं शास्त्रम् इदमुक्तं मया नघ एतद्बुद्ध्वा बुद्धिमान् स्यात् कृतकृत्यश्च भारत। अथ श्री शनि स्तोत्र। दशरथ उवाच नमः कृष्णाय नीलाय शिखिकण्ठनिभाय च नमो नीलमुखाब्जाय नीलोत्पलनिभाय च नमो निर्मांसदेहाय दीर्घश्मश्रुजटाय च नमो विशालनेत्राय शुष्कोदरभयानक नमः परुषनेत्राय स्थूलरोम्णे नमो नमः नमो नित्यं क्षुधार्ताय अतृप्ताय नमो नमः नमो दीर्घाय शुष्काय कालदंष्ट्राय ते नमः नमस्ते घोररूपाय दुर्निरीक्षाय ते नमः नमो घोराय रौद्राय भीषणाय करालिने नमस्ते सर्वभक्षाय वलीमुख नमोऽस्तु ते सूर्यपुत्र नमस्तेस्तु भास्कराभयदायिने अधोदृष्टे नमस्तेस्तु संवर्तक नमो नमः नमो मन्दगते तुभ्यं निस्त्रिंशाय नमो नमः नमो दुःसदेहाय नित्ययोगरताय च ज्ञानदृष्टे नमस्तेस्तु कश्यपात्मजसूनवे तुष्टो ददासि त्वं राज्यं क्रुद्धो हरसि तत्क्षणात् देवासुरमनुष्याश्च सिद्धविद्याधरुरगाः त्वयावलोकिताः सर्वे दैन्यमाशुरजन्ति ते ब्रह्मा शक्रो यमश्चैव ऋषयः सप्तसागराः राज्यभ्रष्टा भवन्तीह तव दृष्ट्यावलोकिताः देशाश्च नगरग्रामाः द्वीपाश्च गिरयस्तथा सरितः सागराः सर्वे नाशं यान्ति समूलतः प्रसादं कुरु मे सौरे वरदोषि महाबल। श्री लक्ष्मी नारायण देवार्पणमस्तु। अथ श्री लक्ष्मी नारायण कवच। श्री भैरव उवाच अधुना देवी वक्ष्यामि लक्ष्मीनारायणस्य ते कवचं मन्त्रगर्भं च वज्रपञ्जरकाख्यया श्रीवज्रपञ्जरं नाम कवचं परमाद्भुतं रहस्यं सर्वदेवानां साधकानां विशेषतः यं धृत्वा भगवान् देवः प्रसीदति परः पुमान् यस्य धारणमात्रेण ब्रह्मा लोकपितामहः ईश्वरोऽहं शिवो भीमो वासवोऽपि दिवस्पतिः सूर्यस्तेजो निधिर्देवी चन्द्रमास्तारकेश्वरः वायुश्च बलवान् लोके वरुणो यादसाम्पतिः कुबेरोऽपि धनाध्यक्षो धर्मराजो यमः स्मृतः यं धृत्वा सहसा विष्णुः संहरिष्यति दानवान् जघान रावणादिश्च किं वक्ष्येऽहमतः परम् कवचस्यास्य सुभगे कथितोऽयं मुनिः शिवः तृष्टुप्छन्दो देवता च लक्ष्मीनारायणो मतः रमा बीजं पराशक्तिस्तारं कीलकमीश्वरी भोगापवर्गसिद्ध्यर्थं विनियोग इति स्मृतः। ॐ अस्य श्री लक्ष्मीनारायण कवचस्य शिवः ऋषिः तृष्टुप्छन्दः श्री लक्ष्मीनारायण देवता श्रीं बीजां ह्रीं शक्तिः ॐ कीलकं भोगापवर्गसिद्ध्यर्थे पाठे विनियोगः। अथ ध्यानम् पूर्णेन्दुवदनं पीतो वसनं कमलासनं लक्ष्म्याश्रितं चतुर्बाहुं लक्ष्मीनारायणं भजे। अथ कवचम् ॐ वासुदेवो वतु मे मस्तकं सशिरोरुहं ह्रीं ललाटं सदा पातु लक्ष्मी विष्णुः समन्ततः ह्यसौ नेत्रेवता लक्ष्मी गोविन्दो जगतां पतिः ह्रीं नासां सर्वदा पातु लक्ष्मी दामोदरः प्रभुः श्रीं मुखं सततं पातु देवो लक्ष्मी त्रिविक्रमः लक्ष्मीकण्ठं सदा पातु देवो लक्ष्मी जनार्दनः नारायणाय बाहू मे
पातु लक्ष्मी गदाग्रजः नमः पार्श्वौ सदा पातु लक्ष्मीनन्दैकनन्दनः अम् आम् ईं ईं पातु वक्षो ॐ लक्ष्मी त्रिपुरेश्वरः ॐ ॐ ह्रीं ह्रीं पातु कुक्षिं ह्रीं लक्ष्मी गरुडध्वजः ह्रीं ह्रीं ऐं ऐं पातु पृष्ठं ह्सौः लक्ष्मी नृसिंहकः ॐ ॐ अम् अः पातु नाभिं ह्रीं लक्ष्मी विष्टरस्रवः खं खं गं घं गुदं पातु श्रीं लक्ष्मी कैटभान्तकः चं छं जं झं पातु शिश्नं लक्ष्मी लक्ष्मीश्वरः प्रभुः ठं ठं डं ढं कटिं पातु नारायणाय नायकः तं थं दं धं पातु चोरु नमो लक्ष्मी जगत्पतिः पं फं बं भं पातु जानु ॐ ह्रीं लक्ष्मी चतुर्भुजः यं रं लं वं पातु जङ्घे ह्सौः लक्ष्मी गदाधरः शं शं सं हं पातु गुल्फौ ह्रीं श्रीं लक्ष्मी रथाङ्गभृत् लं क्षः पादौ सदा पातु मूलं लक्ष्मी सहस्रपात् अङं यं अणं नं मं मे पातु लक्ष्मी सह सकलं वपुः इन्द्रो मां पूर्वतः पातु वहनिर्वहनौ सदावतु यमो मां दक्षिणे पातु नैररित्यां निररितिश्च मां वरुणः पश्चिमे व्यान्मां वायव्येवतु मां मरुत् उत्तरे धनदः पायात् ऐशान्यामीश्वरोऽवतु वज्रशक्तिदण्डखड्ग पाशयष्टिध्वजाङ्किताः सशूलाः सर्वदा पान्तु दिगीषाः परमार्थदाः अनन्तः पात्वधो नित्यम् ऊर्ध्वे ब्रह्मावताच्च मां दश दिक्षु सदा पातु लक्ष्मीनारायणः प्रभुः प्रभाते पातु मां विष्णुर्मध्याह्ने वासुदेवकः दामोदरोऽवतात्सायं निषादौ नरसिंहकः शङ्कर्षणोर्धरात्रे व्यात् प्रभाते व्यात्रिविक्रमः अनिरुद्धः सर्वकालं विश्वक्सेनश्च सर्वतः रणे राजकुले द्यूते विवादे शत्रुसङ्कटे ॐ ह्रीं ह्सौः ह्रीं श्रीं मूलं लक्ष्मीनारायणोऽवतु ॐ ॐ ॐ रणराजचौररिपुतः पायाच्च मां केशवः ह्रीं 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 ह्यः हाय ह्सौः ह्सै ह्सौः वहनेर्वतान् माधवः ह्रीं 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 जलपर्वताग्निभयतः पायादनन्तो विभुः श्रीं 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 शशशाललं प्रतिदिनं लक्ष्मीधवः पातु माम् इतीदं कवचं दिव्यं वज्रपञ्जरकाभिधं लक्ष्मीनारायणस्येष्टं चतुर्वर्गफलप्रदं सर्वसौभाग्यनिलयं सर्वसारस्वतप्रदं लक्ष्मीसंवननं तत्त्वं परमार्थरसायनं मन्त्रगर्भं जगत्सारं रहस्यं त्रिदिवौकसां दशवारं पठेद् रात्रौ रतान्ते वैष्णवोत्तमः स्वप्ने वरप्रदं पश्येत् लक्ष्मीनारायणं सुधिः त्रिसन्ध्यं यः पठेत् नित्यं कवचं मनमुखोदितं स याति परमं धाम वैष्णवं वैष्णवेश्वरः महाचीनपदस्थोऽपि यः पठेदात्मचिन्तकः आनन्दपूरितस्तूर्णं लभेत् मोक्षं स साधकः गन्धाष्टकेन विलिखित रवौ भूर्जे जपन्मनुं पीतसूत्रेण संवेष्ट्य सौवर्णेनाथ वेष्टयेत् धारयेत् कुटिकां मूर्ध्नि लक्ष्मीनारायणं स्मरन् रणे रिपुन् विजित्याशु कल्याणी गृहमाविशेत् वन्ध्या वा काकवन्ध्या वा मृतवत्सा च याङ्गना सा बध्नीयान् कण्ठदेशे लभेत् पुत्रांश्चिरायुषः गुरुपदे शतो धृत्वा गुरुं ध्यात्वा मनुं जपन् वर्णलक्षपुरश्चर्या फलमाप्नोति साधकः बहुनोक्तेन किं देवि कवचस्यास्य पार्वती विनानेन न सिद्धिः स्यान् मन्त्रस्यास्य महेश्वरी सर्वागमरहस्याढ्यं तत्त्वात् तत्त्वं परात् परम् अभक्ताय न दातव्यं कुचैलाय दुरात्मने दीक्षिताय कुलीनाय स्वशिष्याय महात्मने महाचीनपदस्थाय दातव्यं कवचोत्तमं गुह्यं गोप्यं महादेवी लक्ष्मीनारायणप्रियं वज्रपञ्जरकं वर्म गोपनीयं स्वयोनिवत्
अथ श्री सत्यनारायण मंगल स्तोत्र। सत्यावतार रूपाय मंगलाभरणांघ्रये पंपातीरनिवासाय सत्यदेवाय मंगलम्। स्थितमन्नवरग्रामे प्रियसत्यव्रतं प्रभुं स्मरामि वरदातारं सत्यदेवाय मंगलम्। द्वारे कनकदुर्गाते वनदुर्गगिरिस्थिता रामस्तु व्रतशालायां सत्यदेवाय मंगलम्। सत्यनारायणायास्तु सेव्यमानाय निर्जरैः कलिकल्मषनाशाय सत्यदेवाय मंगलम्। सत्याय सत्यरूपाय सत्यानन्दस्वरूपिणे हरिहरस्वरूपाय सत्यदेवाय मंगलम्। अनन्तपद्मनाभाय माङ्गल्यगुणशालिने सेव्यायानन्तलक्ष्म्या च सत्यरूपाय मंगलम्। पद्मनाभस्वरूपाय पर्वतोपरिवासिने सत्यवत्या समेताय सत्यरूपाय मंगलम्। सत्यव्रतस्वरूपाय व्रताचरणमोदिने नित्यव्रतस्वरूपाय सत्यरूपाय मंगलम्। अभीष्टसिद्धिदात्रे च सर्वसद्गुणरूपिणे आश्रितावनदक्षाय सत्यरूपाय मंगलम्। श्रीकृष्णशास्त्रिणा बद्ध यन्त्रमध्यस्थिताय च श्रीकृष्णवंशपालाय सत्यरूपाय मंगलम्। अथ श्री पुरुषोत्तम स्तोत्र। धर्मराज उवाच नमस्ते भगवन् देव लोकनाथ जगत्पते क्षीरोदवासिनं देवं शेषभोगानुशायिनं वरं वरेण्यं वरदं कर्तारम् अकृतं प्रभुं विश्वेश्वरमजं विष्णुं सर्वज्ञं पराजितं नीलोत्पलदलश्यामं पुण्डरीकनिभीक्षणं सर्वज्ञं निर्गुणं शान्तं जगद्धातारमव्ययं सर्वलोकविधातारं सर्वलोकसुखावहं पुराणं पुरुषं वेद्यं व्यक्ताव्यक्तं सनातनं परावराणां स्रष्टारं लोकनाथं जगद्गुरुं श्रीवत्सोरस्कसंयुक्तं वनमालाविभूषितं पीतवस्त्रं चतुर्बाहुं शङ्खचक्रगदाधरं हारकेयूरसंयुक्तं मुकुटाङ्गदधारिणं सर्वलक्षणसम्पूर्णं सर्वेन्द्रियविवर्जितं कूटस्थमचलं सूक्ष्मं ज्योतिरूपं सनातनं भावाभावविनिर्मुक्तं व्यापिनं प्रकृतेः परं नमस्यामि जगन्नाथ मीश्वरं सुखदं प्रभुम् अनन्तं पुण्डरीकाक्षं भक्तानुग्रहकारकं भवबन्धविनाशाय नमामि पुरुषोत्तमं भक्ताभीष्टप्रदातारं दयानिधिमनुत्तमं संसारार्णवतारं तं वन्दे विष्णुं सनातनं यस्य स्मरणमात्रेण पापसङ्घः प्रणश्यति शान्तिर्भवति लोकेषु तं वन्दे गरुडध्वजं लक्ष्मीकान्तं जगन्नाथं राधिकारमणं हरिम् आनन्दरूपिणं देवं नमामि मधुसूदनं पुरुषोत्तममासेतु स्तोत्रमेतत्पठेन्नरः धर्मार्थकाममोक्षांश्च लभते नात्र संशयः इदं पुण्यतमं स्तोत्रं धर्मराजेन भाषितं यः शृणोति सदा भक्त्या विष्णुलोकं स गच्छति। अथ श्रीमद्भगवद्गीता पंचदशोऽध्यायः। श्रीभगवानुवाच ऊर्ध्वमूलमधः शाखम् अश्वत्थं प्राहुरव्ययम् छन्दांसि यस्य पर्णानि यस्तं वेद स वेदवित् अधश्चोर्ध्वं प्रसृतास्तस्य शाखा गुणप्रवृद्धा विषयप्रवालाः अधश्च मूलान्यनुसन्ततानि कर्मानुबन्धीनि मनुष्यलोके न रूपमस्येह तथोपलभ्यते नान्तो न चादिर्न च सम्प्रतिष्ठा अश्वत्थमेनं सुविरूढमूलम् असङ्गशस्त्रेण दृढेन छित्त्वा ततः पदं तत्परिमार्गितव्यम् यस्मिन् गता न निवर्तन्ति भूयः तमेव चाद्यं पुरुषं प्रपद्ये यतः प्रवृत्तिः प्रसृता पुराणी निर्मानमोहाजितसङ्गदोषा अध्यात्मनित्या विनिवृत्तकामा
द्वन्द्वैर्विमुक्ताः सुखदुःखसंज्ञैर् गच्छन्त्यमूढाः पदमव्ययं तत् न तद्भाषयते सूर्यो न शशाङ्को न पावकः यद्गत्वा न निवर्तन्ते तद्धाम परमं मम ममैवांशो जीवलोके जीवभूतः सनातनः मनः षष्ठानीन्द्रियाणि प्रकृतिस्थानि कर्षति शरीरं यद्वाप्नोति यच्चाप्युत्क्रामतीश्वरः गृहीत्वैतानि संयाति वायुर्गन्धानि वाशयात् श्रोत्रं चक्षुः स्पर्शनं च रसनं घ्राणमेव च अधिष्ठाय मनश्चायं विषयानुपसेवते उत्क्रामन्तं स्थितं वापि भुञ्जानं वा गुणान्वितं विमूढानानुपश्यन्ति पश्यन्ति ज्ञानचक्षुषः यतन्तो योगिनश्चैनं पश्यन्त्यात्मन्यवस्थितं यतन्तोऽप्यकृतात्मानो नैनं पश्यन्त्यचेतसः यदादित्यगतं तेजो जगदभासयतेऽखिलं यच्चन्द्रमसि यच्चाग्नौ तत्तेजो विद्धि मामकं गामाविश्य च भूतानि धारयाम्यहमोजसा पुष्णामि चौषधिः सर्वाः सोमो भूत्वा रसात्मकः अहं वैश्वानरो भूत्वा प्राणिनां देहमाश्रितः प्राणापानसमायुक्तः पचाम्यन्नं चतुर्विधं सर्वस्य चाहं हृदि सन्निविष्टो मत्तः स्मृतिर्ज्ञानमपोहनै च वेदैश्च सर्वैरहमेव वेद्यो वेदान्तकृतवेदविदेव चाहं द्वाविमौ पुरुषौ लोके क्षरश्चाक्षर एव च क्षरः सर्वाणि भूतानि कूटस्थोऽक्षर उच्यते उत्तमः पुरुषस्त्वन्यः परमात्मेत्युदाहृतः यो लोकत्रयमाविश्य बिभर्त्यव्यय ईश्वरः यस्मात्क्षरमतीतोऽहम् अक्षरादपि चोत्तमः अतोऽस्मि लोके वेदे च प्रथितः पुरुषोत्तमः यो मामेवं सम्मूढो जानाति पुरुषोत्तमं स सर्वविद् भजति मां सर्वभावेन भारत इति गुह्यतमं शास्त्रम् इदमुक्तं मया नघ एतद्बुद्ध्वा बुद्धिमान् स्यात् कृतकृत्यश्च भारत। अथ श्री शनि स्तोत्र। दशरथ उवाच नमः कृष्णाय नीलाय शिखिकण्ठनिभाय च नमो नीलमुखाब्जाय नीलोत्पलनिभाय च नमो निर्मांसदेहाय दीर्घश्मश्रुजटाय च नमो विशालनेत्राय शुष्कोदरभयानक नमः परुषनेत्राय स्थूलरोम्णे नमो नमः नमो नित्यं क्षुधार्ताय अतृप्ताय नमो नमः नमो दीर्घाय शुष्काय कालदंष्ट्राय ते नमः नमस्ते घोररूपाय दुर्निरीक्षाय ते नमः नमो घोराय रौद्राय भीषणाय करालिने नमस्ते सर्वभक्षाय वलीमुख नमोऽस्तु ते सूर्यपुत्र नमस्तेस्तु भास्कराभयदायिने अधोदृष्टे नमस्तेस्तु संवर्तक नमो नमः नमो मन्दगते तुभ्यं निस्त्रिंशाय नमो नमः नमो दुःसदेहाय नित्ययोगरताय च ज्ञानदृष्टे नमस्तेस्तु कश्यपात्मजसूनवे तुष्टो ददासि त्वं राज्यं क्रुद्धो हरसि तत्क्षणात् देवासुरमनुष्याश्च सिद्धविद्याधरुरगाः त्वयावलोकिताः सर्वे दैन्यमाशुरजन्ति ते ब्रह्मा शक्रो यमश्चैव ऋषयः सप्तसागराः राज्यभ्रष्टा भवन्तिह तव दृष्ट्यावलोकिताः देशाश्च नगरग्रामाः द्वीपाश्च गिरयस्तथा सरितः सागराः सर्वे नाशं यान्ति समूलतः प्रसादं कुरु मे सौरे वरदोषि महाबल। श्री लक्ष्मी नारायण देवार्पणमस्तु। अथ श्री लक्ष्मी नारायण कवच। श्री भैरव उवाच अधुना देवि वक्ष्यामि लक्ष्मीनारायणस्य ते कवचं मन्त्रगर्भं च वज्रपञ्जरकाख्यया श्रीवज्रपञ्जरं नाम
कवचं परमाद्भुतं रहस्यं सर्वदेवानां साधकानां विशेषतः यं धृत्वा भगवान् देवः प्रसीदति परः पुमान् यस्य धारणमात्रेण ब्रह्मा लोकपितामहः ईश्वरोऽहं शिवो भीमो वासवोऽपि दिवस्पतिः सूर्यस्तेजो निधिर्देवी चन्द्रमास्तारकेश्वरः वायुश्च बलवान् लोके वरुणो यादसाम्पतिः कुबेरोऽपि धनाध्यक्षो धर्मराजो यमः स्मृतः यं धृत्वा सहसा विष्णुः संहरिष्यति दानवान् जघान रावणादिश्च किं वक्ष्येऽहमतः परम् कवचस्यास्य सुभगे कथितोऽयं मुनिः शिवः त्रिष्टुप्छन्दो देवता च लक्ष्मीनारायणो मतः रमा बीजं पराशक्तिस्तारं कीलकमीश्वरी भोगापवर्गसिद्ध्यर्थं विनियोग इति स्मृतः। ॐ अस्य श्री लक्ष्मीनारायणकवचस्य शिवः ऋषिः त्रिष्टुप्छन्दः श्रीलक्ष्मीनारायणदेवता श्रीं बीजां ह्रीं शक्तिः ॐ कीलकं भोगापवर्गसिद्ध्यर्थे पाठे विनियोगः। अथ ध्यानम् पूर्णेन्दुवदनं पीतो वसनं कमलासनं लक्ष्म्याश्रितं चतुर्बाहुं लक्ष्मीनारायणं भजे। अथ कवचम् ॐ वासुदेवो वतु मे मस्तकं सशिरोरुहं ह्रीं ललाटं सदा पातु लक्ष्मी विष्णुः समन्ततः ह्यसौ नेत्रेवताल्लक्ष्मी गोविन्दो जगतां पतिः ह्रीं नासां सर्वदा पातु लक्ष्मी दामोदरः प्रभुः श्रीं मुखं सततं पातु देवो लक्ष्मी त्रिविक्रमः लक्ष्मीकण्ठं सदा पातु देवो लक्ष्मी जनार्दनः नारायणाय बाहू मे पातु लक्ष्मी गदाग्रजः नमः पार्श्वौ सदा पातु लक्ष्मी नन्दैकनन्दनः अं आं ईं ईं पातु वक्षो ॐ लक्ष्मी त्रिपुरेश्वरः ॐ ॐ ह्रीं ह्रीं पातु कुक्षिं ह्रीं लक्ष्मी गरुडध्वजः ह्रीं ह्रीं ऐं ऐं पातु पृष्ठं ह्सौः लक्ष्मी नृसिंहकः ॐ ॐ अं अः पातु नाभिं ह्रीं लक्ष्मी विष्टरस्रवः खं खं गं घं गुदं पातु श्रीं लक्ष्मी कैटभान्तकः चं छं जं झं पातु शिश्नं लक्ष्मी लक्ष्मीश्वरः प्रभुः ठं ठं डं ढं कटिं पातु नारायणाय नायकः तं थं दं धं पातु चोरु नमो लक्ष्मी जगत्पतिः पं फं बं भं पातु जानु ॐ ह्रीं लक्ष्मी चतुर्भुजः यं रं लं वं पातु जङ्घे ह्सौः लक्ष्मी गदाधरः शं शं सं हं पातु गुल्फौ ह्रीं श्रीं लक्ष्मी रथाङ्गभृत् लं क्षः पादौ सदा पातु मूलं लक्ष्मी सहस्रपात् अङं यं अणं नं मं मे पातु लक्ष्मी सह सकलं वपुः इन्द्रो मां पूर्वतः पातु वहनिर्वहनौ सदावतु यमो मां दक्षिणे पातु नैररित्यां निररितिश्च मां वरुणः पश्चिमे व्यान्मां वायव्येवतु मां मरुत् उत्तरे धनदः पायात् ऐशान्यामीश्वरोऽवतु वज्रशक्तिदण्डखड्ग पाशयष्टिध्वजाङ्किताः सशूलाः सर्वदा पान्तु दिगीषाः परमार्थदाः अनन्तः पात्वधो नित्यम् ऊर्ध्वे ब्रह्मावताच्च मां दशदिक्षु सदा पातु लक्ष्मीनारायणः प्रभुः प्रभाते पातु मां विष्णुर्मध्याह्ने वासुदेवकः दामोदरोऽवतात् सायं निषादौ नरसिंहकः शङ्कर्षणोर्धरात्रेव्यात् प्रभाते व्यात्रिविक्रमः अनिरुद्धः सर्वकालं विश्वक्सेनश्च सर्वतः रणे राजकुले द्यूते विवादे शत्रुसङ्कटे ॐ ह्रीं ह्सौः ह्रीं श्रीं मूलं लक्ष्मीनारायणोऽवतु ॐ ॐ ॐ रणराजचौररिपुतः पायाच्च मां केशवः ह्रीं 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 ह्सौः ह्सौः वहनेर्वतान् माधवः ह्रीं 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 जलपर्वताग्निभयतः पायादनन्तो विभुः
श्रीं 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 शशशाललं प्रतिदिनं लक्ष्मीधवः पातु माम् इतीदं कवचं दिव्यं वज्रपञ्जरकाभिधं लक्ष्मीनारायणस्येष्टं चतुर्वर्गफलप्रदं सर्वसौभाग्यनिलयं सर्वसारस्वतप्रदं लक्ष्मीसंवननं तत्त्वं परमार्थरसायनं मन्त्रगर्भं जगत्सारं रहस्यं त्रिदिवौकसां दशवारं पठेद् रात्रौ रतान्ते वैष्णवोत्तमः स्वप्ने वरप्रदं पश्येत् लक्ष्मीनारायणं सुधीः त्रिसन्ध्यं यः पठेत् नित्यं कवचं मनमुखोदितं स याति परमं धाम वैष्णवं वैष्णवेश्वरः महाचीनपदस्थोऽपि यः पठेदात्मचिन्तकः आनन्दपूरितस्तूर्णं लभेत् मोक्षं स साधकः गन्धाष्टकेन विलिखित रवौ भूर्जे जपन्मनो पीतसूत्रेण संवेष्ट्य सौवर्णेनाथ वेष्टयेत् धारयेत् कुटिकां मूर्ध्नि लक्ष्मीनारायणं स्मरन् रणे रिपुन् विजित्याशु कल्याणी गृहमाविशेत् वन्ध्या वा काकवन्ध्या वा मृतवत्सा च याङ्गना सा बध्नीयान् कण्ठदेशे लभेत् पुत्रांश्चिरायुषः गुरुपदे सतो धृत्वा गुरुं ध्यात्वा मनुं जपन् वर्णलक्षपुरश्चर्या फलमाप्नोति साधकः बहुनोक्तेन किं देवि कवचस्यास्य पार्वती विनानेन न सिद्धिः स्यान् मन्त्रस्यास्य महेश्वरी सर्वागमरहस्याढ्यं तत्त्वात् तत्त्वं परात् परम् अभक्ताय न दातव्यं कुचैलाय दुरात्मने दीक्षिताय कुलीनाय स्वशिष्याय महात्मने महाचीनपदस्थाय दातव्यं कवचोत्तमं गुह्यं गोप्यं महादेवी लक्ष्मीनारायणप्रियं वज्रपञ्जरकं वर्म गोपनीयं स्वयोनिवत् अथ श्री सत्यनारायण मंगल स्तोत्र सत्यावताररूपाय मंगलाभरणाङ्घ्रये पंपातीरनिवासाय सत्यदेवाय मंगलम् स्थितमन्नवरग्रामे प्रियसत्यव्रतं प्रभुं स्मरामि वरदातारं सत्यदेवाय मंगलम् द्वारे कनकदुर्गाते वनदुर्गगिरिस्थिता रामस्तु व्रतशालायां सत्यदेवाय मंगलम् सत्यनारायणायास्तु सेव्यमानाय निर्जरैः कलिकल्मषनाशाय सत्यदेवाय मंगलम् सत्याय सत्यरूपाय सत्यानन्दस्वरूपिणे हरिहरस्वरूपाय सत्यदेवाय मंगलम् अनन्तपद्मनाभाय माङ्गल्यगुणशालिने सेव्यायानन्तलक्ष्म्या च सत्यरूपाय मंगलम् पद्मनाभस्वरूपाय पर्वतोपरिवासिने सत्यवत्या समेताय सत्यरूपाय मंगलम् सत्यव्रतस्वरूपाय व्रताचरणमोदिने नित्यव्रतस्वरूपाय सत्यरूपाय मंगलम् अभीष्टसिद्धिदात्रे च सर्वसद्गुणरूपिणे आश्रितावनदक्षाय सत्यरूपाय मंगलम् श्रीकृष्णशास्त्रिणा बद्ध यन्त्रमध्यस्थिताय च श्रीकृष्णवंशपालाय सत्यरूपाय मंगलम् अथ श्री पुरुषोत्तम स्तोत्र धर्मराज उवाच नमस्ते भगवन् देव लोकनाथ जगत्पते क्षीरोदवासिनं देवं शेषभोगानुशायिनं वरं वरेण्यं वरदं कर्तारम् अकृतं प्रभुं विश्वेश्वरमजं विष्णुं सर्वज्ञं पराजितं नीलोत्पलदलश्यामं पुण्डरीकनिभीक्षणं सर्वज्ञं निर्गुणं शान्तं जगद्धातारमव्ययं सर्वलोकविधातारं सर्वलोकसुखावहं पुराणं पुरुषं वेद्यं व्यक्ताव्यक्तं सनातनं परावराणां स्रष्टारं लोकनाथं जगद्गुरुं श्रीवत्सोरस्कसंयुक्तं वनमालाविभूषितं पीतवस्त्रं चतुर्बाहुं शङ्खचक्रगदाधरं हारकेयूरसंयुक्तं मुकुटाङ्गदधारिणं
सर्वलक्षणसम्पूर्णं सर्वेन्द्रियविवर्जितं कूटस्थमचलं सूक्ष्मं ज्योतिरूपं सनातनं भावाभावविनिर्मुक्तं व्यापिनं प्रकृतेः परं नमस्यामि जगन्नाथ मीश्वरं सुखदं प्रभुम् अनन्तं पुण्डरीकाक्षं भक्तानुग्रहकारकं भवबन्धविनाशाय नमामि पुरुषोत्तमं भक्ताभीष्टप्रदातारं दयानिधिमनुत्तमं संसारार्णवतारं तं वन्दे विष्णुं सनातनं यस्य स्मरणमात्रेण पापसङ्घः प्रणश्यति शान्तिर्भवति लोकेषु तं वन्दे गरुडध्वजं लक्ष्मीकान्तं जगन्नाथं राधिकारमणं हरिम् आनन्दरूपिणं देवं नमामि मधुसूदनं पुरुषोत्तममासेतु स्तोत्रमेतत् पठेन्नरः धर्मार्थकाममोक्षांश्च लभते नात्र संशयः इदं पुण्यतमं स्तोत्रं धर्मराजेन भाषितं यः शृणोति सदा भक्त्या विष्णुलोकं स गच्छति। अथ श्रीमद्भगवद्गीता पञ्चदशोऽध्यायः। श्रीभगवानुवाच ऊर्ध्वमूलमधः शाखम् अश्वत्थं प्राहुरव्ययम् छन्दांसि यस्य पर्णानि यस्तं वेद स वेदवित् अधश्चोर्ध्वं प्रसृतास्तस्य शाखा गुणप्रवृद्धा विषयप्रवालाः अधश्च मूलान्यनुसन्ततानि कर्मानुबन्धीनि मनुष्यलोके न रूपमस्येह तथोपलभ्यते नान्तो न चादिर्न च सम्प्रतिष्ठा अश्वत्थमेनं सुविरूढमूलम् असङ्गशस्त्रेण दृढेन छित्त्वा ततः पदं तत्परिमार्गितव्यम् यस्मिन् गता न निवर्तन्ति भूयः तमेव चाद्यं पुरुषं प्रपद्ये यतः प्रवृत्तिः प्रसृता पुराणी निर्मानमोहाजितसङ्गदोषा अध्यात्मनित्या विनिवृत्तकामाः द्वन्द्वैर्विमुक्ताः सुखदुःखसंज्ञैर्गच्छन्त्यमूढाः पदमव्ययं तत् न तद्भाषयते सूर्यो न शशाङ्को न पावकः यद्गत्वा न निवर्तन्ते तद्धाम परमं मम ममैवांशो जीवलोके जीवभूतः सनातनः मनः षष्ठानीन्द्रियाणि प्रकृतिस्थानि कर्षति शरीरं यद्वाप्नोति यच्चाप्युत्क्रामतीश्वरः गृहीत्वैतानि संयाति वायुर्गन्धानि वाशयात् श्रोत्रं चक्षुः स्पर्शनं च रसनं घ्राणमेव च अधिष्ठाय मनश्चायं विषयानुपसेवते उत्क्रामन्तं स्थितं वापि भुञ्जानं वा गुणान्वितं विमूढानानुपश्यन्ति पश्यन्ति ज्ञानचक्षुषः यतन्तो योगिनश्चैनं पश्यन्त्यात्मन्यवस्थितं यतन्तोऽप्यकृतात्मानो नैनं पश्यन्त्यचेतसः यदादित्यगतं तेजो जगद्भासयतेऽखिलं यच्चन्द्रमसि यच्चाग्नौ तत्तेजो विद्धि मामकं गामाविश्य च भूतानि धारयाम्यहमोजसा पुष्णामि चौषधिः सर्वाः सोमो भूत्वा रसात्मकः अहं वैश्वानरो भूत्वा प्राणिनां देहमाश्रितः प्राणापानसमायुक्तः पचाम्यन्नं चतुर्विधं सर्वस्य चाहं हृदि सन्निविष्टो मत्तः स्मृतिर्ज्ञानमपोहनै च वेदैश्च सर्वैरहमेव वेद्यो वेदान्तकृतवेदविदेव चाहं द्वाविमौ पुरुषौ लोके क्षरश्चाक्षर एव च क्षरः सर्वाणि भूतानि कूटस्थोऽक्षर उच्यते उत्तमः पुरुषस्त्वन्यः परमात्मेत्युदाहृतः यो लोकत्रयमाविश्य बिभर्त्यव्यय ईश्वरः यस्मात्क्षरमतीतोऽहम् अक्षरादपि चोत्तमः अतोऽस्मि लोके वेदे च प्रथितः पुरुषोत्तमः यो मामेवं सम्मूढो जानाति पुरुषोत्तमं स सर्वविद् भजति मां सर्वभावेन भारत इति गुह्यतमं शास्त्रम् इदमुक्तं मया नघ एतद्बुद्ध्वा बुद्धिमान् स्यात् कृतकृत्यश्च भारत। अथ श्री शनि स्तोत्र। दशरथ उवाच नमः कृष्णाय नीलाय शिखिकण्ठनिभाय च नमो नीलमुखाब्जाय
नीलोत्पलनिभाय च नमो निर्मांसदेहाय दीर्घश्मश्रुजटाय च नमो विशालनेत्राय शुष्कोदरभयानक नमः परुषनेत्राय स्थूलरोम्णे नमो नमः नमो नित्यं क्षुधार्ताय अतृप्ताय नमो नमः नमो दीर्घाय शुष्काय कालदंष्ट्राय ते नमः नमस्ते घोररूपाय दुर्निरीक्षाय ते नमः नमो घोराय रौद्राय भीषणाय करालिने नमस्ते सर्वभक्षाय वलीमुख नमोऽस्तु ते सूर्यपुत्र नमस्तेस्तु भास्कराभयदायिने अधोदृष्टे नमस्तेस्तु संवर्तक नमो नमः नमो मन्दगते तुभ्यं निस्त्रिंशाय नमो नमः नमो दुःसदेहाय नित्ययोगरताय च ज्ञानदृष्टे नमस्तेस्तु कश्यपात्मजसूनवे तुष्टो ददासि त्वं राज्यं क्रुद्धो हरसि तत्क्षणात् देवासुरमनुष्याश्च सिद्धविद्याधरुरगाः त्वयावलोकिताः सर्वे दैन्यमाशु ते ब्रह्मा शक्रो यमश्चैव ऋषयः सप्तसागराः राज्यभ्रष्टा भवन्तीह तव दृष्ट्यावलोकिताः देशाश्च नगरग्रामाः द्वीपाश्च गिरयस्तथा सरितः सागराः सर्वे नाशं यान्ति समूलतः प्रसादं कुरु मे सौरे वरदोषि महाबल। श्री लक्ष्मी नारायण देवार्पणमस्तु। अथ श्री लक्ष्मी नारायण कवच। श्री भैरव उवाच अधुना देवी वक्ष्यामि लक्ष्मीनारायणस्य ते कवचं मन्त्रगर्भं च वज्रपञ्जरकाख्यया। श्रीवज्रपञ्जरं नाम कवचं परमाद्भुतं रहस्यं सर्वदेवानां साधकानां विशेषतः यं धृत्वा भगवान् देवः प्रसीदति परः पुमान् यस्य धारणमात्रेण ब्रह्मा लोकपितामहः ईश्वरोऽहं शिवो भीमो वासवोऽपि दिवस्पतिः सूर्यस्तेजो निधिर्देवी चन्द्रमास्तारकेश्वरः वायुश्च बलवान् लोके वरुणो यादसाम्पतिः कुबेरोऽपि धनाध्यक्षो धर्मराजो यमः स्मृतः यं धृत्वा सहसा विष्णुः संहरिष्यति दानवान् जघान रावणादिश्च किं वक्ष्येऽहमतः परम् कवचस्यास्य सुभगे कथितोऽयं मुनिः शिवः त्रिष्टुप्छन्दो देवता च लक्ष्मीनारायणो मतः रमा बीजं पराशक्तिस्तारं कीलकमीश्वरी भोगापवर्गसिद्ध्यर्थं विनियोग इति स्मृतः। ॐ अस्य श्री लक्ष्मीनारायणकवचस्य शिवः ऋषिः त्रिष्टुप्छन्दः श्रीलक्ष्मीनारायणदेवता श्रीं बीजां ह्रीं शक्तिः ॐ कीलकं भोगापवर्गसिद्ध्यर्थे पाठे विनियोगः। अथ ध्यानम् पूर्णेन्दुवदनं पीत वसनं कमलासनं लक्ष्म्याश्रितं चतुर्बाहुं लक्ष्मीनारायणं भजे। अथ कवचम् ॐ वासुदेवो वतु मे मस्तकं सशिरोरुहं ह्रीं ललाटं सदा पातु लक्ष्मी विष्णुः समन्ततः ह्यसौ नेत्रेवताल्लक्ष्मी गोविन्दो जगतां पतिः ह्रीं नासां सर्वदा पातु लक्ष्मी दामोदरः प्रभुः श्रीं मुखं सततं पातु देवो लक्ष्मी त्रिविक्रमः लक्ष्मीकण्ठं सदा पातु देवो लक्ष्मी जनार्दनः नारायणाय बाहू मे पातु लक्ष्मी गदाग्रजः नमः पार्श्वौ सदा पातु लक्ष्मी नन्दैकनन्दनः अं आं ईं ईं पातु वक्षो ॐ लक्ष्मी त्रिपुरेश्वरः ॐ ॐ ह्रीं ह्रीं पातु कुक्षिं ह्रीं लक्ष्मी गरुडध्वजः ह्रीं ह्रीं ऐं ऐं पातु पृष्ठं ह्सौः लक्ष्मी नृसिंहकः ॐ ॐ अं अः पातु नाभिं ह्रीं लक्ष्मी विष्टरस्रवः
खं खं गं घं गुदं पातु श्रीं लक्ष्मीकैटभान्तकः चं छं जं झं पातु शिष्णं लक्ष्मीश्वरः प्रभुः ठं ठं डं ढं कटिं पातु नारायणाय नायकः तं थं दं धं पातु चोरु नमो लक्ष्मी जगत्पतिः पं फं बं भं पातु जानु ॐ ह्रीं लक्ष्मी चतुर्भुजः यं रं लं वं पातु जङ्घे ह्सौः लक्ष्मी गदाधरः शं शं सं हं पातु गुल्फौ ह्रीं श्रीं लक्ष्मीरथाङ्गभृत् लं क्षः पादौ सदा पातु मूलं लक्ष्मीसहस्रपात् अङं यं अणं नं मं मे पातु लक्ष्मीसह सकलं वपुः इन्द्रो मां पूर्वतः पातु वहनिर्वहनौ सदावतु यमो मां दक्षिणे पातु नैररित्यां निररितिश्च मां वरुणः पश्चिमे व्यान्मां वायव्येवतु मां मरुत् उत्तरे धनदः पायात् ऐशान्यामीश्वरोऽवतु वज्रशक्तिदण्डखड्ग पाशयष्टिध्वजाङ्किताः सशूलाः सर्वदा पान्तु दिगीषाः परमार्थदाः अनन्तः पात्वधो नित्यम् ऊर्ध्वे ब्रह्मावताच्च मां दशदिक्षु सदा पातु लक्ष्मीनारायणः प्रभुः प्रभाते पातु मां विष्णुर्मध्याह्ने वासुदेवकः दामोदरोऽवतात् सायं निषादौ नरसिंहकः शङ्कर्षणोर्धरात्रे व्यात् प्रभाते व्यात्रिविक्रमः अनिरुद्धः सर्वकालं विश्वक्सेनश्च सर्वतः रणे राजकुले द्यूते विवादे शत्रुसङ्कटे ॐ ह्रीं ह्सौः ह्रीं श्रीं मूलं लक्ष्मीनारायणोऽवतु ॐ ॐ ॐ रणराजचौररिपुतः पायाच्च मां केशवः ह्रीं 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 ह्यः हाय ह्सौः ह्यसे ह्सौः वहनेर्वतान् माधवः ह्रीं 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 जलपर्वताग्निभयतः पायादनन्तो विभुः श्रीं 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 शशशाललं प्रतिदिनं लक्ष्मीधवः पातु माम् इतीदं कवचं दिव्यं वज्रपञ्जरकाभिधं लक्ष्मीनारायणस्येष्टं चतुर्वर्गफलप्रदं सर्वसौभाग्यनिलयं सर्वसारस्वतप्रदं लक्ष्मीसंवननं तत्त्वं परमार्थरसायनं मन्त्रगर्भं जगत्सारं रहस्यं त्रिदिवौकसां दशवारं पठेद् रात्रौ रतान्ते वैष्णवोत्तमः स्वप्ने वरप्रदं पश्येत् लक्ष्मीनारायणं सुधिः त्रिसन्ध्यं यः पठेन्नित्यं कवचं मनमुखोदितं स याति परमं धाम वैष्णवं वैष्णवेश्वरः महाचीनपदस्थोऽपि यः पठेदात्मचिन्तकः आनन्दपूरितस्तूर्णं लभेत् मोक्षं स साधकः गन्धाष्टकेन विलिखित रवौ भूर्जे जपन्मनुं पीतसूत्रेण संवेष्ट्य सौवर्णेनाथ वेष्टयेत् धारयेत् गुटिकां मूर्ध्नि लक्ष्मीनारायणं स्मरन् रणे रिपुन् विजित्याशु कल्याणी गृहमाविशेत् वन्ध्या वा काकवन्ध्या वा मृतवत्सा च याङ्गना सा बध्नीयान् कण्ठदेशे लभेत् पुत्रांश्चिरायुषः गुरुपदे शतो धृत्वा गुरुं ध्यात्वा मनुं जपन् वर्णलक्षपुरश्चर्या फलमाप्नोति साधकः बहुनोक्तेन किं देवि कवचस्यास्य पार्वती विनानेन न सिद्धिः स्यान् मन्त्रस्यास्य महेश्वरी सर्वागमरहस्याढ्यं तत्त्वात् तत्त्वं परात् परम् अभक्ताय न दातव्यं कुचैलाय दुरात्मने दीक्षिताय कुलीनाय स्वशिष्याय महात्मने महाचीनपदस्थाय दातव्यं कवचोत्तमं गुह्यं गोप्यं महादेवी लक्ष्मीनारायणप्रियं वज्रपञ्जरकं वर्म गोपनीयं स्वयोनिवत् अथ श्री सत्यनारायण मंगल स्तोत्र। सत्यावताररूपाय मंगलाभरणाङ्घ्रये पम्पातीरनिवासाय सत्यदेवाय मङ्गलं स्थितमन्नवरग्रामे प्रियसत्यव्रतं प्रभुं स्मरामि वरदातारं
सत्यदेवाय मङ्गलम् द्वारे कनकदुर्गाते वनदुर्गगिरिस्थिता रामस्तु व्रतशालायां सत्यदेवाय मङ्गलम् सत्यनारायणायास्तु सेव्यमानाय निर्जरैः कलिकल्मषनाशाय सत्यदेवाय मङ्गलम् सत्याय सत्यरूपाय सत्यानन्दस्वरूपिणे हरिहरस्वरूपाय सत्यदेवाय मङ्गलम् अनन्तपद्मनाभाय माङ्गल्यगुणशालिने सेव्यायानन्तलक्ष्म्या च सत्यरूपाय मङ्गलम् पद्मनाभस्वरूपाय पर्वतोपरिवासिने सत्यवत्या समेताय सत्यरूपाय मङ्गलम् सत्यव्रतस्वरूपाय व्रताचरणमोदिने नित्यव्रतस्वरूपाय सत्यरूपाय मङ्गलम् अभीष्टसिद्धिदात्रे च सर्वसद्गुणरूपिणे आश्रितावनदक्षाय सत्यरूपाय मङ्गलम् श्रीकृष्णशास्त्रिणा बद्ध यन्त्रमध्यस्थिताय च श्रीकृष्णवंशपालाय सत्यरूपाय मङ्गलम्। अथ श्री पुरुषोत्तम स्तोत्र। धर्मराज उवाच नमस्ते भगवन् देव लोकनाथ जगत्पते क्षीरोदवासिनं देवं शेषभोगानुशायिनं वरं वरेण्यं वरदं कर्तारम् अकृतं प्रभुं विश्वेश्वरमजं विष्णुं सर्वज्ञं पराजितं नीलोत्पलदलश्यामं पुण्डरीकनिभीक्षणं सर्वज्ञं निर्गुणं शान्तं जगद्धातारमव्ययं सर्वलोकविधातारं सर्वलोकसुखावहं पुराणं पुरुषं वेद्यं व्यक्ताव्यक्तं सनातनं परावराणां स्रष्टारं लोकनाथं जगद्गुरुं श्रीवत्सोरस्कसंयुक्तं वनमालाविभूषितं पीतवस्त्रं चतुर्बाहुं शङ्खचक्रगदाधरं हारकेयूरसंयुक्तं मुकुटाङ्गदधारिणं सर्वलक्षणसम्पूर्णं सर्वेन्द्रियविवर्जितं कूटस्थमचलं सूक्ष्मं ज्योतिरूपं सनातनं भावाभावविनिर्मुक्तं व्यापिनं प्रकृतेः परं नमस्यामि जगन्नाथ मीश्वरं सुखदं प्रभुं अनन्तं पुण्डरीकाक्षं भक्तानुग्रहकारकं भवबन्धविनाशाय नमामि पुरुषोत्तमं भक्ताभीष्टप्रदातारं दयानिधिमनुत्तमं संसारार्णवतारं तं वन्दे विष्णुं सनातनं यस्य स्मरणमात्रेण पापसङ्घः प्रणश्यति शान्तिर्भवति लोकेषु तं वन्दे गरुडध्वजं लक्ष्मीकान्तं जगन्नाथं राधिकारमणं हरिम् आनन्दरूपिणं देवं नमामि मधुसूदनं पुरुषोत्तममासेतु स्तोत्रमेतत्पठेन्नरः धर्मार्थकाममोक्षांश्च लभते नात्र संशयः इदं पुण्यतमं स्तोत्रं धर्मराजेन भाषितं यः शृणोति सदा भक्त्या विष्णुलोकं स गच्छति। अथ श्रीमद्भगवद्गीता पञ्चदशोऽध्यायः। श्रीभगवानुवाच ऊर्ध्वमूलमधः शाखम् अश्वत्थं प्राहुरव्ययं छन्दांसि यस्य पर्णानि यस्तं वेद स वेदवित् अधश्चोर्ध्वं प्रसृतास्तस्य शाखा गुणप्रवृद्धा विषयप्रवालाः अधश्च मूलान्यनुसन्ततानि कर्मानुबन्धीनि मनुष्यलोके न रूपमस्येह तथोपलभ्यते नान्तो न चादिर्न च सम्प्रतिष्ठा अश्वत्थमेनं सुविरूढमूलम् असङ्गशस्त्रेण दृढेन छित्त्वा ततः पदं तत्परिमार्गितव्यं यस्मिन् गता न निवर्तन्ति भूयः तमेव चाद्यं पुरुषं प्रपद्ये यतः प्रवृत्तिः प्रसृता पुराणी निर्मानमोहाजितसङ्गदोषा अध्यात्मनित्या विनिवृत्तकामाः द्वन्द्वैर्विमुक्ताः सुखदुःखसंज्ञैर् गच्छन्त्यमूढाः पदमव्ययं तत् न तद्भाषयते सूर्यो न शशाङ्को न पावकः यद्गत्वा न निवर्तन्ते तद्धाम परमं मम ममैवांशो जीवलोके जीवभूतः सनातनः मनः षष्ठानीन्द्रियाणि
प्रकृतिस्थानि कर्षति शरीरं यद्वाप्नोति यच्चाप्युत्क्रामतीश्वरः गृहीत्वैतानि संयाति वायुर्गन्धानि वाशयात् श्रोत्रं चक्षुः स्पर्शनं च रसनं घ्राणमेव च अधिष्ठाय मनश्चायं विषयानुपसेवते उत्क्रामन्तं स्थितं वापि भुञ्जानं वा गुणान्वितं विमूढानानुपश्यन्ति पश्यन्ति ज्ञानचक्षुषः यतन्तो योगिनश्चैनं पश्यन्त्यात्मन्यवस्थितं यतन्तोऽप्यकृतात्मानो नैनं पश्यन्त्यचेतसः यदादित्यगतं तेजो जगदभासयतेऽखिलं यच्चन्द्रमसि यच्चाग्नौ तत्तेजो विद्धि मामकं गामाविश्य च भूतानि धारयाम्यहमोजसा पुष्णामि चौषधिः सर्वाः सोमो भूत्वा रसात्मकः अहं वैश्वानरो भूत्वा प्राणिनां देहमाश्रितः प्राणापानसमायुक्तः पचाम्यन्नं चतुर्विधं सर्वस्य चाहं हृदि सन्निविष्टो मत्तः स्मृतिर्ज्ञानमपोहनै च वेदैश्च सर्वैरहमेव वेद्यो वेदान्तकृतवेदविदेव चाहं द्वाविमौ पुरुषौ लोके क्षरश्चाक्षर एव च क्षरः सर्वाणि भूतानि कूटस्थोऽक्षर उच्यते उत्तमः पुरुषस्त्वन्यः परमात्मेत्युदाहृतः यो लोकत्रयमाविश्य बिभर्त्यव्यय ईश्वरः यस्मात्क्षरमतीतोऽहम् अक्षरादपि चोत्तमः अतोऽस्मि लोके वेदे च प्रथितः पुरुषोत्तमः यो मामेवं सम्मूढो जानाति पुरुषोत्तमं स सर्वविद् भजति मां सर्वभावेन भारत इति गुह्यतमं शास्त्रम् इदमुक्तं मया नघ एतद्बुद्ध्वा बुद्धिमान् स्यात् कृतकृत्यश्च भारत। अथ श्री शनि स्तोत्र। दशरथ उवाच नमः कृष्णाय नीलाय शिखिकण्ठनिभाय च नमो नीलमुखाब्जाय नीलोत्पलनिभाय च नमो निर्मांसदेहाय दीर्घश्मश्रुजटाय च नमो विशालनेत्राय शुष्कोदरभयानक नमः परुषनेत्राय स्थूलरोम्णे नमो नमः नमो नित्यं क्षुधार्ताय अतृप्ताय नमो नमः नमो दीर्घाय शुष्काय कालदंष्ट्राय ते नमः नमस्ते घोररूपाय दुर्निरीक्षाय ते नमः नमो घोराय रौद्राय भीषणाय करालिने नमस्ते सर्वभक्षाय वलीमुख नमोऽस्तु ते सूर्यपुत्र नमस्तेस्तु भास्कराभयदायिने अधोदृष्टे नमस्तेस्तु संवर्तक नमो नमः नमो मन्दगते तुभ्यं निस्त्रिंशाय नमो नमः नमो दुःसदेहाय नित्ययोगरताय च ज्ञानदृष्टे नमस्तेस्तु कश्यपात्मजसूनवे तुष्टो ददासि त्वं राज्यं क्रुद्धो हरसि तत्क्षणात् देवासुरमनुष्याश्च सिद्धविद्याधरूरगाः त्वयावलोकिताः सर्वे दैन्यमाशुरजन्ति ते ब्रह्मा शक्रो यमश्चैव ऋषयः सप्तसागराः राज्यभ्रष्टा भवन्तीह तव दृष्ट्यावलोकिताः देशाश्च नगरग्रामाः द्वीपाश्च गिरयस्तथा सरितः सागराः सर्वे नाशं यान्ति समूलतः प्रसादं कुरु मे सौरे वरदोषि महाबल। श्री लक्ष्मी नारायण देवार्पणमस्तु। अथ श्री लक्ष्मी नारायण कवच। श्री भैरव उवाच अधुना देवि वक्ष्यामि लक्ष्मीनारायणस्य ते कवचं मन्त्रगर्भं च वज्रपञ्जरकाख्यया। श्रीवज्रपञ्जरं नाम कवचं परमाद्भुतं रहस्यं सर्वदेवानां साधकानां विशेषतः यं धृत्वा भगवान् देवः प्रसीदति परः पुमान् यस्य धारणमात्रेण ब्रह्मा लोकपितामहः ईश्वरोऽहं शिवो भीमो वासवोऽपि दिवस्पतिः सूर्यस्तेजो निधिर्देवी चन्द्रमास्तारकेश्वरः वायुश्च बलवान् लोके वरुणो यादसाम्पतिः
कुबेरोऽपि धनाध्यक्षो धर्मराजो यमः स्मृतः यं धृत्वा सहसा विष्णुः संहरिष्यति दानवान् जघान रावणादिश्च किं वक्ष्येऽहमतः परम् कवचस्यास्य सुभगे कथितोऽयं मुनिः शिवः तृष्टुप्छन्दो देवता च लक्ष्मीनारायणो मतः रमाबीजं पराशक्तिस्तारं कीलकमीश्वरी भोगापवर्गसिद्ध्यर्थं विनियोग इति स्मृतः। ॐ अस्य श्री लक्ष्मीनारायणकवचस्य शिवः ऋषिः तृष्टुप्छन्दः श्रीलक्ष्मीनारायणदेवता श्रीं बीजां ह्रीं शक्तिः ॐ कीलकं भोगापवर्गसिद्ध्यर्थे पाठे विनियोगः। अथ ध्यानम् पूर्णेन्दुवदनं पीतो वसनं कमलासनं लक्ष्म्याश्रितं चतुर्बाहुं लक्ष्मीनारायणं भजे। अथ कवचम् ॐ वासुदेवो वतु मे मस्तकं सशिरोरुहं ह्रीं ललाटं सदा पातु लक्ष्मी विष्णुः समन्ततः ह्यसौ नेत्रेवताल्लक्ष्मी गोविन्दो जगतां पतिः ह्रीं नासां सर्वदा पातु लक्ष्मी दामोदरः प्रभुः श्रीं मुखं सततं पातु देवो लक्ष्मी त्रिविक्रमः लक्ष्मीकण्ठं सदा पातु देवो लक्ष्मी जनार्दनः नारायणाय बाहू मे पातु लक्ष्मी गदाग्रजः नमः पार्श्वौ सदा पातु लक्ष्मी नन्दैकनन्दनः अं आं ईं ईं पातु वक्षो ॐ लक्ष्मी त्रिपुरेश्वरः ॐ ॐ ह्रीं ह्रीं पातु कुक्षिं ह्रीं लक्ष्मी गरुडध्वजः ह्रीं ह्रीं ऐं ऐं पातु पृष्ठं ह्सौः लक्ष्मी नृसिंहकः ॐ ॐ अं अः पातु नाभिं ह्रीं लक्ष्मी विष्टरस्रवः खं खं गं घं गुदं पातु श्रीं लक्ष्मी कैटभान्तकः चं छं जं झं पातु शिश्नं लक्ष्मी लक्ष्मीश्वरः प्रभुः ठं ठं डं ढं कटिं पातु नारायणाय नायकः तं थं दं धं पातु चोरु नमो लक्ष्मी जगत्पतिः पं फं बं भं पातु जानु ॐ ह्रीं लक्ष्मी चतुर्भुजः यं रं लं वं पातु जङ्घे ह्सौः लक्ष्मी गदाधरः शं शं सं हं पातु गुल्फौ ह्रीं श्रीं लक्ष्मी रथाङ्गभृत् लं क्षः पादौ सदा पातु मूलं लक्ष्मी सहस्रपात् अङं यं अणं नं मं मे पातु लक्ष्मी सह सकलं वपुः इन्द्रो मां पूर्वतः पातु वहनिर्वहनौ सदावतु यमो मां दक्षिणे पातु नैररित्यां निररितिश्च मां वरुणः पश्चिमे व्यान्मां वायव्येवतु मां मरुत् उत्तरे धनदः पायात् ऐशान्यामीश्वरोऽवतु वज्रशक्तिदण्डखड्ग पाशयष्टिध्वजाङ्किताः सशूलाः सर्वदा पान्तु दिगीशाः परमार्थदाः अनन्तः पात्वधो नित्यम् ऊर्ध्वे ब्रह्मावताच्च मां दशदिक्षु सदा पातु लक्ष्मीनारायणः प्रभुः प्रभाते पातु मां विष्णुर्मध्याह्ने वासुदेवकः दामोदरोऽवतात् सायं निषादौ नरसिंहकः शङ्कर्षणोर्धरात्रेव्यात् प्रभाते व्यात्रिविक्रमः अनिरुद्धः सर्वकालं विश्वक्सेनश्च सर्वतः रणे राजकुले द्यूते विवादे शत्रुसङ्कटे ॐ ह्रीं ह्सौः ह्रीं श्रीं मूलं लक्ष्मीनारायणोऽवतु ॐ ॐ ॐ रणराजचौररिपुतः पायाच्च मां केशवः ह्रीं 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 ह्यः हाय ह्सौः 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 वह्निर्वतान् माधवः ह्रीं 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 जलपर्वताग्निभयतः पायादनन्तो विभुः श्रीं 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 शशशाललं प्रतिदिनं लक्ष्मीधवः पातु माम् इतीदं कवचं दिव्यं वज्रपञ्जरकाभिधं लक्ष्मीनारायणस्येष्टं चतुर्वर्गफलप्रदं सर्वसौभाग्यनिलयं सर्वसारस्वतप्रदं लक्ष्मीसंवननं तत्त्वं परमार्थरसायनं मन्त्रगर्भं जगत्सारं रहस्यं त्रिदिवौकसां दशवारं पठेद् रात्रौ रतान्ते वैष्णवोत्तमः
स्वप्ने वरप्रदं पश्येत् लक्ष्मीनारायणं सुधिः त्रिसन्ध्यं यः पठेत् नित्यं कवचं मनमुखोदितं स याति परमं धाम वैष्णवं वैष्णवेश्वरः महाचीनपदस्थोऽपि यः पठेदात्मचिन्तकः आनन्दपूरितस्तूर्णं लभेत् मोक्षं स साधकः गन्धाष्टकेन विलिखित रवौ भूर्जे जपन्मनो पीतसूत्रेण संवेष्ट्य सौवर्णेनाथ वेष्टयेत् धारयेत् कुटिकां मूर्ध्नि लक्ष्मीनारायणं स्मरन् रणे रिपुन् विजित्याशु कल्याणी गृहमाविशेत् वन्ध्या वा काकवन्ध्या वा मृतवत्सा च याङ्गना सा बध्नीयान् कण्ठदेशे लभेत् पुत्रांश्चिरायुषः गुरुपदे सतो धृत्वा गुरुं ध्यात्वा मनुं जपन् वर्णलक्षपुरश्चर्या फलमाप्नोति साधकः बहुनोक्तेन किं देवि कवचस्यास्य पार्वती विनानेन न सिद्धिः स्यान् मन्त्रस्यास्य महेश्वरी सर्वागमरहस्याढ्यं तत्त्वात् तत्त्वं परात् परम् अभक्ताय न दातव्यं कुचैलाय दुरात्मने दीक्षिताय कुलीनाय स्वशिष्याय महात्मने महाचीनपदस्थाय दातव्यं कवचोत्तमं गुह्यं गोप्यं महादेवी लक्ष्मीनारायणप्रियं वज्रपञ्जरकं वर्म गोपनीयं स्वयोनिवत् अथ श्री सत्यनारायण मंगल स्तोत्र सत्यावतार रूपाय मंगलाभरणांघ्रये पंपातीरनिवासाय सत्यदेवाय मंगलम् स्थितमन्नवरग्रामे प्रिय सत्यव्रतं प्रभुं स्मरामि वरदातारं सत्यदेवाय मंगलम् द्वारे कनकदुर्गाते वनदुर्गगिरिस्थिता रामस्तु व्रतशालायां सत्यदेवाय मंगलम् सत्यनारायणायास्तु सेव्यमानाय निर्जरैः कलिकल्मषनाशाय सत्यदेवाय मंगलम् सत्याय सत्यरूपाय सत्यानन्दस्वरूपिणे हरिहरस्वरूपाय सत्यदेवाय मंगलम् अनन्तपद्मनाभाय माङ्गल्यगुणशालिने सेव्यायानन्तलक्ष्म्या च सत्यरूपाय मंगलम् पद्मनाभस्वरूपाय पर्वतोपरिवासिने सत्यवत्या समेताय सत्यरूपाय मंगलम् सत्यव्रतस्वरूपाय व्रताचरणमोदिने नित्यव्रतस्वरूपाय सत्यरूपाय मंगलम् अभीष्टसिद्धिदात्रे च सर्वसद्गुणरूपिणे आश्रितावनदक्षाय सत्यरूपाय मंगलम् श्रीकृष्णशास्त्रिणा बद्ध यन्त्रमध्यस्थिताय च श्रीकृष्णवंशपालाय सत्यरूपाय मंगलम् अथ श्री पुरुषोत्तम स्तोत्र धर्मराज उवाच नमस्ते भगवन् देव लोकनाथ जगत्पते क्षीरोदवासिनं देवं शेषभोगानुशायिनं वरं वरेण्यं वरदं कर्तारम् अकृतं प्रभुं विश्वेश्वरमजं विष्णुं सर्वज्ञं पराजितं नीलोत्पलदलश्यामं पुण्डरीकनिभीक्षणं सर्वज्ञं निर्गुणं शान्तं जगद्धातारमव्ययं सर्वलोकविधातारं सर्वलोकसुखावहं पुराणं पुरुषं वेद्यं व्यक्ताव्यक्तं सनातनं परावराणां स्रष्टारं लोकनाथं जगद्गुरुं श्रीवत्सोरस्कसंयुक्तं वनमालाविभूषितं पीतवस्त्रं चतुर्बाहुं शङ्खचक्रगदाधरं हारकेयूरसंयुक्तं मुकुटाङ्गदधारिणं सर्वलक्षणसम्पूर्णं सर्वेन्द्रियविवर्जितं कूटस्थमचलं सूक्ष्मं ज्योतिरूपं सनातनं भावाभावविनिर्मुक्तं व्यापिनं प्रकृतेः परं नमस्यामि जगन्नाथ मीश्वरं सुखदं प्रभुम् अनन्तं पुण्डरीकाक्षं भक्तानुग्रहकारकं भवबन्धविनाशाय नमामि पुरुषोत्तमं भक्ताभीष्टप्रदातारं
दयानिधिमनुत्तमं संसारार्णवतारं तं वन्दे विष्णुं सनातनं यस्य स्मरणमात्रेण पापसङ्घः प्रणश्यति शान्तिर्भवति लोकेषु तं वन्दे गरुडध्वजं लक्ष्मीकान्तं जगन्नाथं राधिकारमणं हरिम् आनन्दरूपिणं देवं नमामि मधुसूदनं पुरुषोत्तममासेतु स्तोत्रमेतत् पठेन्नरः धर्मार्थकाममोक्षांश्च लभते नात्र संशयः इदं पुण्यतमं स्तोत्रं धर्मराजेन भाषितं यः शृणोति सदा भक्त्या विष्णुलोकं स गच्छति। अथ श्रीमद्भगवद्गीता पञ्चदशोऽध्यायः। श्रीभगवानुवाच ऊर्ध्वमूलमधः शाखम् अश्वत्थं प्राहुरव्ययम् छन्दांसि यस्य पर्णानि यस्तं वेद स वेदवित् अधश्चोर्ध्वं प्रसृतास्तस्य शाखा गुणप्रवृद्धा विषयप्रवालाः अधश्च मूलान्यनुसन्ततानि कर्मानुबन्धीनि मनुष्यलोके न रूपमस्येह तथोपलभ्यते नान्तो न चादिर्न च सम्प्रतिष्ठा अश्वत्थमेनं सुविरूढमूलम् असङ्गशस्त्रेण दृढेन छित्त्वा ततः पदं तत्परिमार्गितव्यम् यस्मिन् गता न निवर्तन्ति भूयः तमेव चाद्यं पुरुषं प्रपद्ये यतः प्रवृत्तिः प्रसृता पुराणी निर्मानमोहाजितसङ्गदोषा अध्यात्मनित्या विनिवृत्तकामाः द्वन्द्वैर्विमुक्ताः सुखदुःखसंज्ञैर्गच्छन्त्यमूढाः पदमव्ययं तत् न तद्भाषयते सूर्यो न शशाङ्को न पावकः यद्गत्वा न निवर्तन्ते तद्धाम परमं मम ममैवांशो जीवलोके जीवभूतः सनातनः मनः षष्ठानीन्द्रियाणि प्रकृतिस्थानि कर्षति शरीरं यद्वाप्नोति यच्चाप्युत्क्रामतीश्वरः गृहीत्वैतानि संयाति वायुर्गन्धानि वाशयात् श्रोत्रं चक्षुः स्पर्शनं च रसनं घ्राणमेव च अधिष्ठाय मनश्चायं विषयानुपसेवते उत्क्रामन्तं स्थितं वापि भुञ्जानं वा गुणान्वितं विमूढानानुपश्यन्ति पश्यन्ति ज्ञानचक्षुषः यतन्तो योगिनश्चैनं पश्यन्त्यात्मन्यवस्थितं यतन्तोऽप्यकृतात्मानो नैनं पश्यन्त्यचेतसः यदादित्यगतं तेजो जगद्भासयतेऽखिलं यच्चन्द्रमसि यच्चाग्नौ तत्तेजो विद्धि मामकं गामाविश्य च भूतानि धारयाम्यहमोजसा पुष्णामि चौषधिः सर्वाः सोमो भूत्वा रसात्मकः अहं वैश्वानरो भूत्वा प्राणिनां देहमाश्रितः प्राणापानसमायुक्तः पचाम्यन्नं चतुर्विधं सर्वस्य चाहं हृदि सन्निविष्टो मत्तः स्मृतिर्ज्ञानमपोहनै च वेदैश्च सर्वैरहमेव वेद्यो वेदान्तकृतवेदविदेव चाहं द्वाविमौ पुरुषौ लोके क्षरश्चाक्षर एव च क्षरः सर्वाणि भूतानि कूटस्थोऽक्षर उच्यते उत्तमः पुरुषस्त्वन्यः परमात्मेत्युदाहृतः यो लोकत्रयमाविश्य बिभर्त्यव्यय ईश्वरः यस्मात्क्षरमतीतोऽहम् अक्षरादपि चोत्तमः अतोऽस्मि लोके वेदे च प्रथितः पुरुषोत्तमः यो मामेवं सम्मूढो जानाति पुरुषोत्तमं स सर्वविद् भजति मां सर्वभावेन भारत इति गुह्यतमं शास्त्रम् इदमुक्तं मया नघ एतद्बुद्ध्वा बुद्धिमान् स्यात् कृतकृत्यश्च भारत। अथ श्री शनि स्तोत्र। दशरथ उवाच नमः कृष्णाय नीलाय शिखिकण्ठनिभाय च नमो नीलमुखाब्जाय नीलोत्पलनिभाय च नमो निर्मांसदेहाय दीर्घश्मश्रुजटाय च नमो विशालनेत्राय शुष्कोदरभयानक नमः परुषनेत्राय स्थूलरोम्णे नमो नमः नमो नित्यं क्षुधार्ताय अतृप्ताय नमो नमः नमो दीर्घाय शुष्काय कालदंष्ट्राय ते नमः नमस्ते घोररूपाय दुर्निरीक्षाय ते नमः नमो घोराय रौद्राय भीषणाय करालिने
नमस्ते सर्वभक्षाय वलीमुख नमोऽस्तु ते सूर्यपुत्र नमस्तेस्तु भास्कराभयदायिने अधोदृष्टे नमस्तेस्तु संवर्तक नमो नमः नमो मन्दगते तुभ्यं निस्त्रिंशाय नमो नमः नमो दुःसदेहाय नित्ययोगरताय च ज्ञानदृष्टे नमस्तेस्तु कश्यपात्मजसूनवे तुष्टो ददासि त्वं राज्यं क्रुद्धो हरसि तत्क्षणात् देवासुरमनुष्याश्च सिद्धविद्याधरुरगाः त्वयावलोकिताः सर्वे दैन्यमाशु ते ब्रह्मा शक्रो यमश्चैव ऋषयः सप्तसागराः राज्यभ्रष्टा भवन्तीह तव दृष्ट्यावलोकिताः देशाश्च नगरग्रामाः द्वीपाश्च गिरयस्तथा सरितः सागराः सर्वे नाशं यान्ति समूलतः प्रसादं कुरु मे सौरे वरदोषि महाबल। श्री लक्ष्मी नारायण देवार्पणमस्तु।